ओम। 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 ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयन् नमामि चिन्मयं देवं सद्गुरुं ब्रह्म विद्वरं सद्गुरुं ब्रह्म विद्वरं यो अन्तःप्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्य अखिल शक्तिधरस्वधाम्नाम् अन्यांशास्त्रचरणं श्रवणं त्वदादि प्राणान् मुमोच भगवते पुरुषाय तुभ्यं प्राणान् मुमोच भगवते पुरुषाय तुभ्यं हरिः ओम। ओम श्री गुरुभ्यो नमः। हरिः ओम। अगजानन पद्मार्कं गजाननः महर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। श्री महागणपतये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्री हयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्री महासरस्वत्यै नमः। उमा कोमल हस्ताब्ज संभावित ललाटकं हिरण्यकुण्डलं वन्दे कुमार पुष्करस्रजं वेट्रिवेल् मुरुगनिक् हर हरो हर भूतनाथ सदानंद सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामिये शरणमय्यप्पा कोमलं कूजनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। सायंकाले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणाङ्गं सुरवरगणिकां मोहनापाङ्गमूर्तिं सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्यासहस्रैः वन्देऽहं रासकेली रतिमतिशुभगं पश्य गोपालकृष्णम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासं चन्दाद्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्गौ सुबाहुं मृदुलसदुदरं काञ्चनं छायचेलं चारुस्निग्धोरुरम्भो रुहललितपदं भावयेऽहं भवन्तम्। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। सदा सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा। मोक्षाब्धिसारमय भागवताख्य दद्नो नारायणीय नवनीत महो गृहीत्वा मायामयौग परितप्त जनाय योगान् नारायण अवनिसुताय नमोस्तु तस्मै। गंगा गीता च गायत्रपि च तुलसिका गोपिकां चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टापि यत्रान्यपि च कलिसमये त्वत्प्रसादात् प्रवृद्ध्या क्षिप्रं मुक्तिप्रधानी त्वभिदतु मां सञ्जयेताम्। हरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द गोविन्द। श्री पोन्न गुरुवायूरप्पने शरणं आनंद चिन्मयने शरणं चोट्टानिकर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन् नमस्ते।
कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजे मनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजौ ह महर्षयः पुलकधरैकलेबरैः ऊरु ऊदुहिरे ऊरु ऊदुहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनी भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभः प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नद गोदरम् क्वथत्तनौ पशुपकुले सवात्सके विदन्निदन् त्वमपि विवेशिथ प्रभो सुहृज्जनौ विशरणमाशु रक्षितुम् गलोदरे विपुलिशत वर्ष्मणा त्वया महोरघे लुठति निरुद्धमारुते द्रुतं भवान् विद्दलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ शनं दिवि त्वदुपगमार्थमास्थितम् महासुरप्रभवमहो महो महत् विनिर्गते त्वयि निलीनमञ्जसा शनं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले नुलुतुरथो न तनुतः भोजनोत्सवम् विशानिकामपि मुरलीं नितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजिथ त्रिदश गणैर्मुदानुतः सुखाशनन्त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतिस्त्रिदश वरै जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं च चतुर्विधम् नारायण अखिलगुरो भगवन् नमस्ते। Lalita J, unmute. Last time also say. अन्या वीक्षन्ते भूमातिरे ब्रह्मा इंद्रे Lalita ji, turn towards the laptop, please. वत्साल वीक्षिवशे उत्तरे कालानि कामहिव धातुमतानुवर्ति वंसा विभुक्ति बलो गत्वा तदानीं भुक्तौ तिरोधित सरोज कुमारान् तत्सायतस्तदनुगोपगणायतस्तं चित्तादिभान्तमुपले Lalita धवलादिति ji,
Please adjust your position. We are not able to enjoy it. Your audio is not good. Oh, So just sit facing the laptop properly. yes. वत्सानुवीक्ष्य विवशे पशुपोत्करे नहीं वत्सानुवीक्ष्य विवशे पशुपोत्करे तानाने तु काम इव धातृमतानुवर्ती त्वं स्वामी भुक्त कबलो गतवांस्तदानीं भुक्तांस्तिरोधित सरोज भवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादि भाण्ड मुरली गवलादिरूपः प्राग्विप्रहृत्य विपिनेषु विचिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्य गवलादिमयं दधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः असादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कश्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतिं वनिताश्च गावः एवं प्रतिक्षण विजृंभित हर्ष भार निःशेष गोपगण लालित भूरि मूर्तिं वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीप्तृशः प्रतिनवान् मकुटात् गदादि भूषां चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्र भोगशयनान् नयनाभिरामान् लीला निमीलित दृशः सनकादि योगी व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमान् निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष धाता माया निमग्न हृदयो विमुमोह यावत् एको बभूविथ तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति धातरि धाम याते ओतैः समं प्रमुदितैः प्रविशन्निकेतं वातायला वातालयाधिपविभो परिपाहि रोगात् नारायण अखिल गुरो भगवन् नमस्ते अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रा परित्राण कृतेव तीर्णः तदेव देव रभतास्त्वदायत् कदापि रामेण समौ वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगा धेनुककाननं त्वम् उतालताली निवहे त्वदुक्त्या बलेन धूते तबलेन दोर्भ्यां मृदुकरश्च भय मृदुकरश्चाभ्यपतत् पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो दैनुकपालनेऽहं कथं वदन् दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीगणस्त्वं तदीयभृत्या नपि जम्बुकत्वे नोपागता नग्रज संयुतस्त्वं जम्बूफलानीव तदा निरस्तः तालेषु खेलन् भगवन् निरास्तः विनिघ्नति तय्यथा जम्बुकौघं सनामकत्वात् वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यतीतेति मन्ये तवावतारस्य फलं
मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं च तन्मेहेतिहासी बालैः समन्तालफलान्यभुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तेर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यधाद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् नारायण अखिल गुरु भगवन् नमस्ते। त्वत्सेवोत्कत्सौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनः प्राते स्नेहवान् भोगलोले तार्क्ष्यो साक्षात् दैक्षताग्रे कदाचित् त्वद्वाजक्षतल्लक्ष्ययन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्षीलदर्पात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधा त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षताः क्ष्वेलवेगा पक्षिप्राताः पीतुरभ्यपतन्तः कारुण्याद्रन् त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तम् तय्युत्तामग्रीष्म तप्ताः गोपाला व्यापिबन् श्वेलतोऽयम् नद्य जीवान् विच्युतां क्षमातलितान् विश्वान् पश्यन्युच्चतत्वन् दयाद्रः प्राप्योपान्तं जीवयामासि दद्राक्पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेषु त्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वत्मालिङ्गं दृष्टनाना प्रभावाः गावश्चैव लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागा बभ्रुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्युन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं श्वेलवेगो मुकुन्दे त्विक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवनपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्माया वायुगेहाधिनाथ नारायणा अखिल गुरु भगवन् नमस्ते। अथ वारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिथतीरगनीपतरुं विषमारुतशोषितपर्णचयम् अतिरुह्य पदाम्बुरुहेण च शतं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरण्यतपः परिघू
शूणितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतु गुरुभारविकम्पिवृजुम्भिजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षु पितभ्रमतोदरवारिनिनादभरैः उदकादुदगादुरगाधिपतिस्त्वदुपान्तमशान्तरुषान्दमनाः फणशृङ्गसहस्रविनिसृमरज्ज्वलदग्निकणोग्रविशम्भुधरम् पुरतः फणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्विषस्वशनूक्ष्मभरः स महाभुजगः परिदर्श्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवादुदुगम्यतहासु जुषा भवताम् अतिरुह्य ततः फणिराजफणा नृते भवता मृदुपादरुच कलशिञ्जितनूपुरमञ्जुमिलत् करकङ्कणसङ्कुलसङ्क्वणितं जहृषः पशुपास्तुतुषुर्मुनयो शुशुववुषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगतात् बोलिए श्री कालियमर्दन भगवान नारायण अखिल गुरो भगवन् नमस्ते सुचिरकम्बितकुण्डलमण्डलः सुचिरमीशननर्दितपन्नगे अमरताडितदुन्दुभि सुन्दरं वियति गायति दैवतयौवते नमति यद्यतमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरं व्यहरथाकरतालमनोहरं त्वदवभग्नविमुग्नपणागणे गलितशोणितशोणितपादसी पणिपथाववसीदति सन्नताः तदवलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतत्वथनु भावविलीनहृतो हिताः मुनिभिरप्यनवाप्यपदैस्वस्तवैर्नुनुवुरीश भवन्तमयन्नितं फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा पणिपतिर्भवताच्युतजीवितस्त्वयि समर्पित मूर्तिरवानमत् रमणकं व्रजवारिति मध्यगं पणिरि पूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् पणिपतिर्निरगातुरगैः समम् पणिवधूजनदत्मणिव्रजज् पणिवधूजनदत्तमणिव्रजज्
वलितहारदुकूलविभूषितः तडगतैः प्रमथाश्रुविमिश्रितैः समगताः स्वजनैर्दिवसावतौ निशिपुनस्तमसाव्रजमन्दिरम् व्रजतुमक्षमयेव जनोत्करे स्वपिति तत्र भवच्चरणाश्रये तव कृशानुररुन्धसमन्ततः प्रबुदिताथ पालये त्वदय तत्तरवान् पशुपालकान् अवितुमाशुपपाधमहानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यदुध्नाक्रययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे तुरितैः सह मे गतान् नारायण किल गुरु भगवन्नमस्ते। राम सखः क्वापि दिने कामद भगवन् गतो भवान् विपिनम् सूनुभिरपि गोपानान् धेनुभिरभि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावन श्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावक निधन स्पृहयालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्ब नामा प्रलम्ब बाहुं भवन्तमापेदे जानन्नप्य विजानन्निव तेन समं निबद्ध सौहार्दः वटनिकटे पटुपशुप व्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् संघं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् कल्पित विजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामान मध्यथाः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु राम विजित प्रलम्बः जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहित गरिमभरे दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः वन्मुखमालोक्य दूरतो रामः विगत भयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनम् हत्वा दानववीरं प्राप्तं बलमालिलिङ्गतः प्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमणरगणैः नारायण अखिल गुरो भगवन् नमस्ते त्वयि There's विहरणलोले 11th one is there. Turn the page. आलम्बो भुवनानां प्रालम्ब निधनमेव मारचयन् कालं विहाय सद्यः लोलम्ब रुचे हरे हरे क्लेशान् नारायण अखिल गुरो भगवन् नमस्ते त्वयि विहरणलोले बालजालैर्प्रलम्ब प्रमदनसविलम्बे देदवः स्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमहिषी काख्यमीशां बभूवुः अनधिगतनिधाघ खौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननन्थेन वस्ताः
तव विरह विषण्णा ऊष्मलं ग्रीष्मताप प्रसर विसरतम्भस्याकुलस्तम्भमापुः तदनु सहायैर्दूरमन्विष्य सौरे गलितशरणिमुञ्जारण्य सञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमाणे तु मारात् द्वयि गतवती हि सर्वतोऽग्निर्जजुम्बे सकलहरिति दीप्ते घोरपाङ्गात् भीमे शिखिनि विहतमार्गा अर्थदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपघातस्त्वां तपहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वम् वृषमिति तव वाचा मीलिताक्षेषु तेषु क्वनु तव तहनोऽसौ पुत्रमुञ्चाटवीसा सपति विवृतेरेते हन्त भाण्डीरदेशे जय जय तव माया केयमीशेति तेषान् नुतिभिरुदितहासौ बन्धनानाविलासः पुनरविपिनान्ते प्राचरः पाडलादिः प्रसव विकरमात्रा घाह्य धर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुञ्चोषयन्तं तव भुजवदुदञ्जत् भीरितेजः प्रवाहं मनैशीर्यामुनेषु स्थलेषु तदनु त्वत्पुरुषतुल्यभाभे विकससदमलिविद्युत्पीतवासो विलासैः सकलभुवनभाजाम् अर्षतां वर्षवेलां क्षितिधर कुहरेषु स्वैरवासिवनैषीः कुहलतलविविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवखेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्बस्तोमपुष्पाञ्जलिञ्ज प्रविदधनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलितपुरां मानयन् काननेषु तृणममलवान्ते चारु सञ्चारयन् घाः पवनपुरपते त्वं देहि मे देहसौख्यं नारायण अखिल गुरु भगवन् नमस्ते। त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्म तत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमाद्विलोकनरतास्ततस्ततः गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयस्त्वद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण्य दुरतस्त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे त्वय्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणधुतखेचरीकुलं निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुपूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं
तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः खेचरिः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्य धन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुरश्चयेत्याकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गनाश्चित्तयो निजज्ञितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यन्न तस्यान्न वा स्यात् तासां त्वेकं तदद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेशं नारायण अखिल गुरुगुरो भगवन्नमस्ते मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्ष्यो गिरिजां समार्चिचन् तव नाम कथारताः समं सुदृशः प्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितौ व्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसी मन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वथो वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहः विटपन्त्वन्तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वः सुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ब्रुवति व्यामुमुहे वधूजनैः अयि जीवचिरं किशोरनः तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजे क्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवङ्गिरमप्यदामुदा विदितन्ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरम् यमुनापुलिने स चन्द्रिकाः क्षणदा इत्यबलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्ष्यते वदनाब्जंशनकैर्गृहं इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हरत्वरयामे सकलामयावलिम् कात्यायनि महामाये महायोगिन्यधीश्वरि नन्दगोपसुतं देवी पतिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजाञ्चक्रः कुमारिकां नारायण अखिलगुरो भगवन्नमस्ते ततश्च वृन्दावनतोऽतिदूरः वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजङ्गना कदम्बकानुग्रहणागृहं वहन् ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुदितं तृषाकुलम् अदूरतो यज्ञपरां द्विजां प्रति व्यसर्जयो दीदिवियाचनायतान् गतेष्वथोतेष्वभिधाय तेऽभिधाम् कुमारकेष्वोदनयात्युषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिम्
न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समायुयुर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेद्य यद्भङ्ग्रहणीजनाय मां दिशेयुरन्नं करुणाकुला इमाः इति स्मिताध्रं भवतेरिता गताः ते दारजनय्य याचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरङ्घृतत्वप्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिच्छं चिकुरेकपोलयोः सत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः तदा च काचित् उपागमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्यान्यनुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयोज्झति गृहं विलोक्य यज्ञाय विसर्जयन्मिनाः चकर्थं भृतनपित्तास्वगृहणान् निरूप्य दोषन्निजमङ्गना जने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबद्धत्तत्त्वय्यभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धिमिगदान् नारायण अखिल गुरु भगवन् नमस्ते। Manish, you could unmute, please. कदाचित् गोपालान् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनय मृदुनन्दादिपशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननुविधेयो मघवतः मखो वर्षे वर्षे सुखयति सवर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवा हि पशवः इति श्रुत्वा वाचं पितुरयि भवानाह सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचल भर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणिदेवाः क्षितितले ततस्तेऽप्याराध्याः इति जगदिथं त्वन्निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तः बलिमददुरुच्चैः क्षितिभृते यधुः प्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादः शैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवन्तान् किमिह वितथं मे निगदितं गिरीन्द्रोऽनन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषाः
अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तनित्युक्ताः चहुषुरखिला गोकुलजुषः परिप्रीता याताः खलु भवदुपेता व्रजजुषः व्रजं यावत्तावत् निजमखविभङ्गन् निशमयन् भवन्तं जानन्नपि अधिकरजसाक्रान्तहृदयः न सेहे देवेन्द्रः त्वदुपरचितात्मोन्नतिरपि मनुष्वत्वं यातः मधुभिदपि देवेष्वविनयं विधत्ते चेन्नष्टः त्रिदश सदसां कोऽपि महिमा ततश्च ध्वंसिष्ये अशुपहतकस्य श्रियमिति प्रवृत्तस्त्वाञ्जेतुं स किल मघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्थेऽन्यैरन्तः दहनमरुदाद्यैर्विहसितः भवन्मायानैव त्रिभुवनपते मोहयति कम् सुरेन्द्रः क्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातः गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान् नारायण अखिल गुरो भगवन् नमस्ते। ददृशिले किल तत्क्षणमक्षतस्तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलाङ्गताः व्रजपदोपरिवारिधरास्त्वया विपुलकरकमिश्रैस्तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन् मा बिभेतेत्यभाणीः कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदममूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमृश्रान् धेनुकोपानधस्तात् उपनिदधदधत्था हस्तपद्मेन शैलम्। बोलिए श्री गोवर्धन गिरि भगवान की जय। भवति विधृत शैले बालिकाभिर्वयस्यैः अपि विहित विलासं केलिलापादिलोले सविधमिलितधेनूरेकहस्तेन कण्डूयति सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् गिरिरेष तौ वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलन्विति त्वदवलोकिभिराकथि गोपकैः अहह धार्ष्ट्यममुष्यवटोर्गिरिं व्यथितबाहुरसावरोपयेत् इति हरेस्त्वयि बद्धविहर्गणः दिवि सचत्पकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलित सर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधिः समुपाद्रवत् शममुपेयुचि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहित भूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कश्रमः इति नु तिस्त्रिदशैः कमलापते गुरुपुरालय पालय माङ्गदात् नारायण अखिल गुरो भगवन् नमस्ते।
आलोक्य शैलोद्धरणादिरूपम् प्रभावमुच्छैस्तव गोपलोकाः विश्वेश्वरन् त्वामभिमत्य विश्वे नन्दम् भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वाधिकस्त्वय्यनुराग एषाम् ऐधिष्ठतावद्बहुमानभारः तथोपमानोदित तत्त्वबोध सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावसन्यष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामङ्कितमभ्यषिञ्चत् ऐरावतोपारितदिव्यगङ्गापातोभिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपपातः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता पुरुषेण नीतस्तमानेतुमगापुरी त्वं पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तक्षणमत्मगेहां पिता वदत्तच्छरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशास्तान् स्फुरत्परानन्दरसप्रवाह पूर्णकैवल्यमयपयोधौ चिरं निमग्ना खलु गोपसाङ्गः त्वयैव भूमन् पुनरुद्धृतास्ते करबरदरवेवं देवपुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः नारायण अखिलगुरो भगवन् नमस्ते गोपीजनाय कथितनियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिकां यमुना वनान्ते सम्मूर्च्छनाभिरुदिरस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तरालम् त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेह कृत्य निरतस्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागताननु तथैव विभूषिताभ्यः तायैव संरुचिरे तव लोचनाया हारन्नितम्बभुवि काञ्चन धारयन्ती काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाषैव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जित कञ्चुलीका व्यामोहतः परवधूभिरक्ष्यमाणा भिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयाति भारराज्याभिषेकविधये कलशीधरे वा काश्चिद् गृहात् किल निरेतुमपारयन्त्यः
त्वामेव देवहृदये सुदृढुं विभाव्य देहं विधूय परचित्सुखरूपमेकं त्वामाविशन् परमिमाननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यः नार्यो गताः परमहंसगतिं क्षणेन तन्त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धास्मिताद्रवदनः करुणावलोकी निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणः त्वमवेक्ष्यमाणः विश्वैकहृद्यहर मे पवनेश रोगान् नारायण अखिलगुरो भगवन्नमस्ते उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपि ता जगात वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मं धर्म्यं खलु ते वचनम् कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मेनीदृशस्फरन् दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरं विलेपुस्ताः तासां हृदितैर्लपितैः करुणाकुलमानसो मुरारे त्वम् ताभिः समं प्रवृत्तः यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत् सुन्दर यमुना तटान्तवीतीषु गोपीजनोत्तरीयैः आपादितः संस्तरो न्यशीतस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गलालोकमाकुली च कृशे वासो हरणदिने यद्वासो हरणं प्रतिश्रुतं तासां तदपि विभोरसविवशः स्वान्तानां कान्तशुभ्रो वामददाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजम् नन्दसुतत्वान् त्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः विरहे स्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वम् वितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधा तुङ्गपयोधर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तम् पवनपुराधीश शमय सकलगदान् नारायण अखिलगुरो भगवन् नमस्ते स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदबम्बुजाक्ष्यः निलीयते सौमयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्न पारम् हा चूत हा चम्पक कर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैश्च कचोरः इत्यादि तास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति
त्वां भावना चक्षुषि वीक्ष्य काचित् तापस्तापं सखीनां द्विगिणीचकार त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तान् ददृशुश्च राधाम् ततः समन्ता विपिने समन्तात् तमोवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रादुरासीरयि मन्दहासि संदिग्ध संदर्शनमात्मकान्तं त्वां वीक्ष्य तन्यः सहसा तदानीं किं चक्रुः प्रमदाति भारात् सत्वं गदात् पालय मारुतेश नारायण अखिल गुरो भगवन् नमस्ते तव विलोकनात् कृष्ण गोपिका जनाः प्रमद संकुलाः कृष्ण पंकजे क्षण अमृतधारया कृष्ण संप्लुता इव स्तिमिततान्दधुः कृष्ण त्वत्पुरोगताः तदनु काचन कृष्ण त्वत्कराम्बुजम् सपदि गृह्णति कृष्ण निर्विशङ्कितम् घनपयोधरे कृष्ण सन्निधाय सा पुलक संवृता कृष्ण तस्थुषीचिरम् तव विभोः परा कृष्ण कोमलं भुजम् निजगलान्तरे कृष्ण पर्यवेष्टयत् गलसमुद्गतं कृष्ण प्राणमारुतम् प्रतिनिरुन्धतीव कृष्ण अतिहर्षुला अपगतत्रपा कृष्ण कापि कामिनी तव मुखाम्बुजा कृष्ण पूगचर्वितम् प्रतिगृह्य तत् कृष्ण वक्त्र पंकजे निदधति गता कृष्ण पूर्णकामताम् विकरुणो वने कृष्ण संविहाय माम् अपगतोऽसि का कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्ण तावदेकया सजललोचनं कृष्ण वीक्षितो भवान् इति मुदाकुलैः कृष्ण वल्लभी जनैः सममुपागतो कृष्ण यामुने तटे मृदुकुचाम्बरैः कृष्ण कल्पितासने घुसृणभासुरे कृष्ण पर्यशोभथाः कतिविधा कृपा कृष्ण केऽपि सर्वतः धृतदयोदया कृष्ण केचिदाश्रिते कतिचिदीदृशा कृष्ण मादृशेष्वपीति अभिहितो भवान् कृष्ण वल्लभी जनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनता मयि राधे प्रेम कातरे मयि तु चेतसो राधे वोढुवृत्तये कृतमिदं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम तदिह रम्यतां राधे रम्ययामिनीषु अनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्ण मोदमेदुरैः व्रजवधूजनैः कृष्ण साकमारमन् कलितकौतुको कृष्ण रासखेलने गुरुपुरीपते कृष्ण पाहि मां गदात् नारायण अखिल गुरो भगवन् नमस्ते केशपाशधृतपिञ्चिका मकरकुण्डलम् हारजालवनमालिका ललित मङ्गरागघनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितमुदञ्च दंशुमणि नूपुरम् रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले
गण्डलोलमणिकुण्डले युवतिमण्डलेऽथ परिमण्डले अन्तरा सकलसुन्दरीयुगळमिन्दिरा रमणसञ्चरन् मञ्जुलान्तदनुरासकेलिमयि कञ्चनाभ समुपादधाः वासुदेव तव भासमानमहि रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोत्थ सुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृतताळमेलमनो न मनोहरम् पाणिसङ्क्वणितकङ्कणञ्च मुहुरंसलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेथ ललिताङ्गहार लुलिताङ्गहार मणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् स्विन्नसन्नतनु वल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमौसमवलम्बते स्म भृशतान्तिभार मुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारनव सौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरु पुलकाङ्कुरम् कापि गुण्डभुवि सन्निधाय निज कण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरम् भुवनसुन्दरो हि नटनान्तरे त्वामवाप्य दधुरङ्गना किमुनसम्मदोन्मद दशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्म सम्मदरसाकुलाः सदसि केवलन् न ऋतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकन्दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनौ विलाय विहृतौ समाप्य च ततो विभो केलिसंहृदित निर्मलाङ्गनवघर्मलेश सुभगात्मनां मन्मथा सहन चेतसां पशुपयोषितां सुकृत चोदितः तावदाकलितमूर्तिरादधित मारवीर परमोत्सवान् केलिभेद परिलोलिताभिरति लालिताभिरबलालिभिः वैरमीशननुसूरजापयसि चारुनाम विहृतिं व्यधाः काननेऽपि च विस्तारि शीतलकिशोर मारुतमनोहरे सूनसौरभमये विलोसितविलासिनी शतविमोहनम् कामिनीरितहि यामिनीषु खलु कामनीयक निधे भवान् पूर्णसम्मदरसार्णवङ्कमपि योगि गम्य मनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्त
भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपगमनीय कृष्ण परिपाहि माम् नारायण अखिलगुरो भगवन्नमस्ते। इति त्वैरसाकुलं रमितवल्लभे वल्लभा कदापि पुरमम्बिका कमितुरम्बिका कानने समेत्य भवदा समन्निशि निषेव्य दिव्योत्सवम् सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमथोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदेऽन्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतम् बभो स च निजान्तनुं समुपसाद्य वैद्याधरी सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनीन् क्वचिदपाहसं तैह मां यथुर्वाहसं भवत्पदसमर्पणादमलताङ्गतोऽस्मीत्यसौ स्तुवन्निजपदञ्ययौ रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जारधनुदानुगः स किल शङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्त्वमथ मुक्तिनारीजनम् रुरोजिथ शिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सावनेषु लीलापरम् मनोभव मनोहरं रसितवेणुनादामृतम् भवन्तममरीदृशाममृतपारणादायिनम् विचिन्त्य किमुनालपन् विरहतापिता गोपिका भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्ठुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोऽथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसान्निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वमभियन्तम् सङ्गृह्य रभसादभियन्तम् भद्ररूपमपि दैत्यमभद्रम् मर्दयन्नमदयसुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनि वृषस्थितिरूर्व्यां वर्धते च वृषचेतसि भूयान् मोद इत्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरम् वीक्ष्यतामयमिहोक्ष विभेदी इत्थमातः सितैः सह गोपैः गेहकस्त्वमववात पुरेश नारायण अखिल गुरो भगवन्नमस्ते। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेषि तुरिष्टबन्धुः त्वां सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षैः नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधिगोपवाटीं प्रमज्य पापः पुनरापतत्वाम् तार्क्ष्यापिताङ्ग्रेस्तव तार्क्ष एषः चिक्षेप वक्षो भुवि नाम पादम् भृगोः पदाघात कथान्निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलन्द्राक् अमुञ्च चिक्षेपि तदूरदूरम् सम्मूर्च्छितोऽपि ह्यतमूर्च्छितेन क्रोधोष्मणा खादितुमादृतस्त्वाम् त्वां वाह दण्डे कृतदिश्यवाह दण्डन्यथास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोऽसुराणां प्रसादकेनोत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयम्
कंसाय ते शौरिसुतत्वमुक्त्वा तन्तद्वधोक्तं प्रतिरुज्यवाच प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्ते निलायन क्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायः व्योमाभिदो व्योमचरोपरोधी सचोरपालायित वल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वा पिदथे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलाम्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेश पायाः नारायण अखिल गुरो भगवन् नमस्ते। कंसोऽथ नारद गिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमकच्छलदो भवन्तम् आदेनुमेन महिनो दहिनाथशायिन् अक्रूर एष भवतं कृपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमधिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन्मनोरथगणां स्त्वयि धार्यमाणान् आस्वादयन्मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पदि न किञ्चिदविव्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं प्रक्ष्यामि किं सितविनाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्तन्निनाय स भवन्मयमेव मार्गं भूयः क्रमादभिविशन् भवतं कृपूतं वृन्दावनं हरविरिञ्जसुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवावन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृदि स्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जात एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानः गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुलोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तर्ब्रह्मानुभूतिरससिन्धुमिवोद्भवन्तम् सायन्दनप्लवविशेषविविक्तगात्रौ दौपीतनीलरुचिराम्बरलोभनीयौ नादिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवान् ददर्श दूरात्रदात्समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत्थ गृहन्निनेथ नन्देन सागममिदादरमर्चयित्वा तय्यादवन् तदुदितान्निशमय्य वार्ताम् गोवेषु भूपति निदेशकदा निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बद इति प्रमदाभिरुच्चैः आशङ्कितो निशिब मरुत्पुरनाथपायाः नारायण अखिल गुरो भगवन्नमस्ते निशमय्यत वाथयानवार्तां भृशमार्ताः पशुपालबालिकास्ताः किमिदं कथन्वितीमाः समवेताः परिदेवितान्यकुर्वन्
करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः पतनः किमु दैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरन्नितं विनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वः भविता साधु मयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसितावधूरकार्षीः सविषादबरन् स याच्ञमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः मनसा बहुलेन वल्लभानां मनसा चानुगतोत्थ वल्लभानां वनमार्तमृगौ विषण्ण वृक्षं समतीतो यमुना तटीम् अयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदौ विभोस्ते ननु चित्रं त्ववलोकनौ समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौगपरीतमालुलोके सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वाम् किमु शीतलिमा महाञ्जले यत्पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णौ शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नारायणा अखिलगुरो भगवन्नमस्ते। सम्प्राप्तो मथुरान् दिनार्थविगमे तत्रान्दरस्मिन् वसन्नारामे विहिदासनः सखिजनैर्यातः पुरीमीक्षितुम् प्रापो राजपदं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिकलैराकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विरसत्पयोधररुचो लोलाभवदृष्टिवत् हारिण्यास्त्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योलसिताः कजौखरुचिवत् राजत्कलापश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृता सोऽप्यापपुण्याङ्गतिम् भूयो वायकमेकमायतमदिं तोषेण द्वेषोचितं दाश्वासं स्वपदन्निनेथ सुकृतं को वेद जीवात्मनाम् मालाभिस्तभगैस्तवैरपि पुनर्माला कृता मानितो भक्तिं तेन वृतान् दिदेशितपराल्लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृति
चित्तस्तामृजतामतः प्रतयुतुं गात्रेऽपि तस्या स्फुटम् गृह्णन् मञ्जुकरेण तामुदनयस्तावत् जगत्सुन्दरी तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् दत्तते स्म शक्यनुगुणम् ताम्बूलमाल्यातिकम् गृह्णानः कुसुमादिकिञ्जन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बदहाय दौत्य विपुला मार्त्युं प्रजामि प्रभो येषामीति विमुक्तयापि भगवन्नालेपदात्र्यातया दूरात् कादरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमिदत्वदागममहा हर्षो ललद्देवकी वक्षोज प्रगलत् पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण न तेजसानुपुरुषैर्दूरेण दत्तान्तरः स्लग्भिर्भूषितमर्चितं वरधनुर्मामेदि वादात् पुरः प्रागृह्णा समरोपयः किल समा प्राक्षीरभाक्षीरपि छुक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चाबध्वं समहाध्वनिस्तव विभो देवानरोमाञ्जयत् कंसस्यापि च वेबुदुस्तदुदितः कोदण्डघण्टद्वयी चण्डाभ्याहदरक्षिपूरुषरवैरुत्पूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन्नानन्दन्नवतारकार्यघटनात् पादेश संरक्ष माम् नारायण अखिल गुरो भगवन् नमस्ते प्रातः सन्त्रस्त भोज क्षितिपति वचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चात् अभिययुषि गते नन्दगोपेति हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषः रङ्गद्वारङ्गतो भूः कुपितकुवलया पीडनागावलीढम् पापिष्ठापेहि मार्गादृतमिति वचसा निष्ठुरक्रुद्धबुद्धेरम्भष्ठस्य प्रणोदादधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपी कुचकलश चिरस्पर्धिनः कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्य झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेर्भिर्ललितविरचितं राधिकायै दिशेति गृह्णानन्दं तमं सेयुतमथ हलिना रङ्गमङ्गाविशन्तम् त्वां मङ्गल्याङ्गभङ्गीरभसरुतमनोलोचना वीक्ष्य हंहो धन्यो हि नन्दो नहि पशुपालाङ्गनानो यशोदा नो धन्ये क्षणा स्म स्त्रीजगति वयं मेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्र प्रकाशम् गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदा वेदितो
दृष्ट्वा थत्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापा सरसमभिजगुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामञ्चाभिपेदे झट झटिति मिथो मुष्टिपातातिरूक्षम् उत्पाता पातनाकर्षण विविधरणा न्यासतां तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयम् भूरिशो बन्धमोक्षात् हाधिकष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् चाणूरन्तं करोद्भ्रामण विगलदसुं पोथयामासिथोर्व्या पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समशिषत् दूरमुत्सारणाय हृष्टो दुष्टोक्तिभिस्त्वं गरुडैव गिरिं मञ्चन्नुदञ्च खड्गव्यावल्गुदुः सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि धिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वधोत्था परमयं वासनाकालने मेहे तद्धातृन्नष्टपिष्ट्वा धृतमथ पितरौ सन्नमुन्नग्रसेनम् कृत्वा राजानमुच्चैर्यदुकुलमखिलम् मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममर गुरोराप्तनीतिं सखायम् लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् नारायण अखिल गुरो भगवन् नमस्ते ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीकृष्णार्पणमस्तु सदा सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द गोपिका जीवनस्मरणम् गोविन्द गोविन्द Hari Om everyone. Thank you for joining. Good. So one sankalpa which we had taken to do up till 75 is completed. In our next session, we'll do the 75th Dashaka. Lovely chanting. The starting was though poor, and I was thinking what has happened to everybody. But somehow from 60th Dashaka, it picked up. And in the middle of 60s, when the kids came in, it was so very beautiful. And so beautiful. The Rasa Panchak was done excellent. Gopi Geet was so well done. The Rasa Leela was done so well. So beautiful. And some of the Dashakams like really good. Anika's chanting, Anish, Prahlad, Arjun's chanting. It's like, it's a wonder how kids come. I don't know how much they practice and they come.
or they just come and it flows through them. Because I'm sure all of you must have practiced your Dashakam, but God alone knows when the spotlight is on, probably something goes wrong. Anyways, so next, whenever we hold the class, we'll spend some time on Dhyana Shlokas. Huh? There are errors coming in Dhyana Shloka, which should not be at all. And Dhyana Shloka should be perfected, and I'd ask that everybody should read, at least be able to read it, if not memorize, but we'll need to take one session on Dhyana Shlokas. Some earlier tunes were very off tunes. And sometimes the pronunciations, the meaning is only changing. So still we need to improve, especially in the first 10 dashakams, lot of pronunciations, the meaning was getting opposite. So we will have to really focus on that aspect. See, one dashakam, when you say that means you feel like one chapter. But you see it that way, no? That it's only 10 shlokas we have to do. So this, when the roster is put, even if you do like one slok in the morning, one in the evening, in 5 days you would finish. And then the remaining 2 days there are to polish. So not to do the whole dashakam at one go. One slok, it's like only 10 shlokas. If we will say, then it becomes very easy. One dashakam feels like one big chapter. And then, the stamina is lost or the concentration is lost. Because I'm sure everybody who have come so well prepared, so lovely altar, so well dressed, then where is the spelling mistake? Means I felt at one point, oh, do I have to teach everything again? Is everything forgotten? Like that a feeling came. But then later on it caught up. So, okay, that feeling has gone. But it's only a thing that it will come with practice. This is our first one for 51 to 75. Okay. This is the first one. So there will be difficulty. Unlike the first 25, 30, how many times you all have chanted and you all had the Tuesday extra class and how many times you have done. So that's completely a different this. But now you must, you see, we finished it by 6:30. That means the 25 we have finished. Though it was anew, the speed was all good. We have finished by 6:34 to be precise. So the speed is good. Now only pronunciation practice and the tune is forgetting. So when you get your own dashakas, stick on to your tune. Especially like this, the last one when the meter comes in Sraddhara and previous one which Leelama chanted, which was in this, which one? Shardula Vikridita. So sometimes Shardula Vikrita and Sraddhara would be like a confusion. But other dashakam should not get confused state. So I think more practice only. But in spite of that, in spite this being our first one for 51 to 75, it was awesome, I would say. So that way it is excellent. But again, not to get carried away with that, we need our Mahapranas right, where we are breaking, is it correct? Sometimes the pronunciation, if you're not chanting that then the meaning is going opposite. That one alphabet is going to make a game changer. So what are we asking for? So like that in Sri Suktana, Bhagya Alakshmi should come Alakshmi. So many Bhagya Lakshmi only people say, then it is opposite only. Alakshmi, let it go out. Lakshmi should come in. So like that, some major problems are there if you are not holding on to the pronunciations, but it will come with practice. Awesome. Let us clap for ourselves, pat our backs, and then the next parayan we will do is 76 to 100. So in between now, we won't stop anywhere. Only thing Monday, whether I'm taking or not, I'll let you know. Or next week for that matter, Monday and Tuesday, I'm not sure because of this Vishu. I'm not sure how much of kitchen time I will have to spend and how much people I have to entertain. So I'm not sure whether I'll get my own time to sit. So let us end today's session and leave it for Daily Gita. 5 more minutes are there. If anybody wants to say anything, please do say. Hari Om Varshaji, I was wondering if you could post the audio for each verse. After 454, we don't have, so I was struggling a bit from the
Yes, I have to post for a long time. It has not happened. I should soon be able to do it. Only one in between I posted the Panchad, Rasa Panchadhyay. So we asked and it happened at that spirit. So we find that one's tune drifts because. But YouTube videos are there. So one can always go back to YouTube. Okay. And post by the time and post the obvious. We were doing from the YouTube, but then, the starting, I struggle because I'm not innately musical. So. But you chanted the other second, you did well. So thank you, everyone. Hopefully you have enjoyed. And so now we are getting, into it. Now after this one, slowly Krishna's Leelas will slowly end and then we'll get into the Vedanta of it. By the time that 90 Dashakam comes, it's going to take longer time. We won't be doing 4 Dashakams a week at all. Maybe 1 Dashakam, including Monday, Tuesday class. It might happen that way because it gets longer, bigger, and the meaning gets deeper. So keep practicing. Don't end the day without chanting at least 1 Dashakam. Don't end the day without it. Otherwise, it's a problem. That has to come in the routine. 1 Dashakam minimum. There are people who do 10 Dashakam. There are people who do 5 Dashakam. But minimum for us, at least we keep 1 Dashakam. Every day. Daily. So something like that we'll have to bind ourselves. So, and that is possible. So, to do it daily, irrespective of whether you are traveling, whether you are going anywhere, whether you've gone for a movie, whether you have got late night guests, whatever it is, not to sleep without doing that. Yes. And I do the Bhagavad aspect of it. And I found that when you put into the Sankalpa, it happens. So it is only on the self-experience and saying that. It's not just to a vain talk. And it's been now years that even if I'm traveling, I travel with Bhakti. Even to Mahakumbha, we did 24 hours car drive. In the car drive, I switched on the light and I have chanted the Bhagavatam for that food, inspired. So when we commit that, then the joy of that is very different. So it's in the mind, if you commit it in the mind and you start carrying on and uphold your own vow that you have taken, when you do that day after day, that only gives you the energy to hold on. And then Bhagwan takes care that all the atmosphere he gives conducive so that your vow completes. And we have seen even the Sraddhara meter is finishing in 5 minutes. So none of the Dashakam is going to go beyond 5 minutes. So unless we chant with slow and bhav and expression, it will go maybe to 6 minutes or maybe 7. There is no Dashakam of 8 minutes at all. So I think 5 to 7 minutes we can spend every day. It's possible. And unless we do that, it's not going to happen. So one must start reading once. From the new Dashakam like this you have to do. And once from 1 to 10 like that, 11 to 20 like that you should do. So thank you everyone. And next we begin 75th. We will finish that and then we go ahead. So it is going to be Kamsa's Vadha. That's going to happen. And we'll take it up. Hari Om everyone. Hari Om. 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 Hari Om Varsha ji. Hari Om Sue. Hari Om Varsha. Hari Om. Hari Om. Hari Om Varsha ji. Hari Om. Hari Om Varsha ji. Hari Om, my dear. Lama, your Dashakam was so good. I enjoyed and I loved I loved one fact that you unmuted when the previous Dashakam was finishing and you were so ready, alert, prepared for altar, your Bal, Mukundam, and everything was perfect. Lama, that was a joy to see. Good. Good. Thank you, Lalita ji.
Okay, because of, okay, that Sutak you have. Sutak is there. Okay, that's good. Thank you. So I'll end the session so that the daily Gita can start on time. Hari Om, everyone. Hari Om, Hari Om. Hari Om. Thank you very much, Varshaji. Thank you, Sri.